गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम ओम अत्र प्रवेशः कथम् इत्युक्ते आदौ रूपान्तरेण प्रवेशः इति आक्षेपकः प्रवेशः न युज्यते इति ब्रूते। एकदेशी विविध विकल्पान् करोति। एकदेशी वेदान्त एकदेशी एकदेशी इत्युक्ते वेदान्तेषु एव कश्चन अन्यः इति अन्यतमः। वेदान्तिषु कश्चन अन्यतमः विविध विकल्पान् करोति। एवं भवति किं तत् किन्तु शास्त्रेण प्रवेशस्य उक्तत्वात् कीदृशः स प्रवेशः इति निश्चेतव्यः। प्रवेशः कीदृशः इति निश्चेतव्यः। सो आदौ ब्रूते रूपान्तरेण प्रवेशः तन्न युज्यते। कुतः? स एव इति उक्तत्वात्। प्रथमविकल्पः स एव इति उक्तत्वात् रूपान्तरेण प्रवेशः न युज्यते। द्वितीयप्रश्नः, I think that prathama ekadeshinah vikalpa, I think we will number them so it becomes easy to understand. Prathama rupantarena praveshaha, dvitiyaha savayavasyaiva praveshaha iti brute. Allave savayavasya praveshaha na yujyate kuta iti chet niravayavaha iti sakshat upanishadeva brute. तृतीय विकल्पं करोति प्रतिबिंब रूपेण प्रवेशः। अंदरे प्रतिबिंब रूपेण प्रवेशः इत्युक्ते को अर्थः? स्वयं न प्रविशति, तस्य प्रतिनिधिः प्रविशति। प्रतिबिंबः कः? तस्य प्रतिनिधिः। प्रतिरूपम् अथवा प्रतिनिधिः स्वयं न प्रविशति, बिंबं न प्रविशति, प्रतिबिंबं प्रविशति। अंद्रे तस्य प्रतिनिधिः कल्पितरूपं प्रविशति, स्वयं तु तत्रैव तिष्ठति। एवं बिम्बप्रतिबिम्बयोर्भेदं कृत्वा एकः वास्तविकः, द्वितीयः तस्य कल्पितरूपः इति। सो प्रतिबिम्बप्रवेशवत् इति चेत् न। कुतः? अत्रापि पुनः प्रवेशः तत् सृष्ट्वा तदेवानुप्राविशतु, स्वयं प्रविशति इति उच्यते मंत्रे स्वयं तत्रैव तिष्ठति, तस्य प्रतिनिधिः प्रतिरूपः प्रविशति इति। प्रतिनिधि इत्युक्ते रिप्रेजेंटेटिव। कश्चन अन्यः अस्य कस्मिन् अंद्रे अंशेन सदृशः, अंशेन भिन्नः। प्रतिनिधि प्रतिबिंबः इत्युक्ते को अर्थः? बिंबप्रतिबिंबयोः संबंधः कः? अंशेन सदृशः, अंशेन भिन्नः। अल्लवे? प्रतिनिधिः कः? प्रतिनिधिः मम विषयान् मम हृदयमेव ब्रूते, मत्पक्षतः गच्छति। प्रतिनिधिः दूतः। प्रतिनिधिः अथवा दूतः यदि अहं प्रेषयामि प्रतिनिधिम् अथवा दूतं, सः मत्पक्षतः गच्छति, मत्पक्षं प्रस्तौति, मदभिप्रायं करोति, किन्तु अहं साक्षात् न भवामि, किन्तु अंशेन ममाभिप्रायं तत्र प्रस्तौति। एवं प्रतिनिधिः प्रतिबिम्बमपि तथैव। प्रतिबिम्बं फोटो, चित्रं। प्रतिबिम्बम् इत्युक्ते फोटो वा चित्रं वा प्रतिबिम्बं सर्वमपि एकमेव। फोटो मादृश रूपं धारयति, किन्तु अहमेव न भवामि। अहमेव मम चित्रं न भवामि, किन्तु मद् लक्षणानि कानिचन भवन्ति तत्र। एवमेव प्रतिबिम्ब इति इत्युक्ते एवमेव। अत्र प्रतिबिम्बः जीवः ईश्वरस्य प्रतिबिम्बः इति यत्र तत्र भाष्यकारैः गृह्यते। ईवन् ब्रह्मसूत्रेषु अपि अदेनु सूर्यप्रतिबिम्बः नो प्रतिबिम्ब सूर्यप्रतिबिम्ब वा प्रतिबिम्ब सूर्यवत् इति सूत्रमस्ति। तत्र भाष्यकारः केवलं स एव ब्रह्म इति अत्र अध्यास, स एव ब्रह्म अत्र कल्पिततया भाति इत्येव उच्यते।
किन्तु प्रतिबिम्बं नाम अन्यः अस्ति, बिम्बात् अन्यः इति नोच्यते, अन्यत्वकल्पना अस्ति। सी सर्पो नाम रज्जुतः अन्यः प्रतिनिधिर्नास्ति, तत्र रज्जुरेव अन्यथा गृहीतः, भ्रान्तिमात्रं। सर्पः रज्जुरेव सर्पत्वेन गृहीतः, किन्तु सर्पः अत्र व्याख्यानकाराणां प्रक्रियायां यथा जगत् अनिर्वचनीयजगत् सृज्यते, अनिर्वचनीयजगत् सृज्यते, अनिर्वचनीयजगत् सृष्टिकाले विद्यते, ज्ञानकाले पुनः तत्सर्वं बाधित्वा ब्रह्मणा एको भवति। तत्र किञ्चित् उत्पद्यते पुनरेकी भवति इति वत् ब्रुवन्ति ते। तथैव जीवोऽपि प्रतिबिम्बः इत्युक्ते ब्रह्मणः किञ्चित् अन्यथा रूपः, ज्ञाने सति तेनैव एकी भवति इति। तत्र प्रतिबिम्बो नाम पृथक् नास्ति। प्रक्रियायां, भाष्यप्रक्रियायाम् अथवा सच्चिदानन्देन्द्रस्वामीजी प्रक्रियायां प्रतिबिम्बस्तु केवल दृष्टान्तः, वस्तुतः प्रतिबिम्बः इति न मन्तव्यः, वस्तुतः प्रतिबिम्बः इति न मन्तव्यः, केवलं दृष्टान्तः। अत्र पश्य, भामतीकाराः प्रतिबिम्बदृष्टान्तं यद्यपि यदा दृष्टान्तः आयाति दृष्टान्तं ब्रूते, किन्तु स्वमनसि अवच्छेददृष्टान्तमेव अवस्थेव दृष्टान्तमेव रोचयति। अवच्छेद इत्युक्ते यथा घटाकाशः महाकाशात् परिच्छिन्नः। घटाकाशः महाकाशस्यैव अंशः, परिच्छिन्न अंशः तावदेव, किन्तु आकाशः स्वरूपतः एक एव, परिच्छेदं दृश्यते स्वरूपतः एक एव। प्रतिबिम्बे किं भवति? यद्यपि स्वरूपतः एक एव भवति, किन्तु दर्शनकाले किञ्चित् अन्यदिव भाति। प्रतिबिम्बः दर्शनकाले बिम्बात् किञ्चित् भिन्नं भवति। प्रतिबिम्बः दर्पणे दृश्यते, बिम्बस्तु अत्र तिष्ठति, किञ्चन भेदो अस्ति। अत एव एवं भेदं गृहीत्वा परस्परं विवदन्ते, विवदाते इति उभौ पक्षौ विवदाते। प्रतिबिम्बवादिनो मन्यन्ते अवच्छेदः न प्रतिबिम्ब एव युज्यते इति। ते मन्यन्ते ब्रह्मणः प्रतिबिम्बः एव न भवति इति ते आक्षेपं कुर्वन्ति। ब्रह्मणः निराकारत्वात् प्रतिबिम्बः कथं भवति? अत्र अस्य आक्षेपस्य को अर्थः? एते तत् समर्थयन्ति, अस्तु प्रतिबिम्बः भवति, निराकारस्यापि प्रतिबिम्बो भवति। आकाशः यद्यपि निराकारः, जले नद्याम् अथवा नद्यां वा तडागे वा आकाशः प्रतिबिम्बितो दृश्यते न वा? अतएव निराकारस्यापि प्रतिबिम्बो सम्भवति। आदौ प्रतिबिम्बः वस्तुतः भवति इति किमर्थमुच्यते? प्रतिबिम्बस्तु केवल दृष्टान्तः। जीवः स्वरूपेण ब्रह्मैव, दर्शनकालेपि ब्रह्मैव, केवलं कल्पितः। कल्पितः इत्युक्ते प्रत्ययमात्रं। बुद्धौ एव अन्यथा भवति, अन्यथा बुद्धिर्भवति, वस्तुतः भेदो नास्ति। यथा सर्पः द्रष्टुः, सर्पद्रष्टुः बुद्धौ एव सर्पो इति मन्यते, सर्पो इति बुद्धिरस्ति, किन्तु तत्र सर्पः रज्जुरेव, सर्पो नाम नास्त्येव। तथैव जीवोऽपि अज्ञानकालेऽपि ब्रह्मैव। जीवः अज्ञानकालेऽपि ब्रह्ममात्रमस्ति, अज्ञानकालेऽपि न किञ्चित् भिद्यते, प्रतिबिम्बवदपि कल्पितरूपेणापि न भिद्यते, अधुनापि ब्रह्मैव अस्ति, स्वतः सिद्धं ब्रह्मैव। दुःखं मन्यते, कर्तारं मन्यते,
परिच्छिन्न बुद्धिरेव अस्ति, वस्तुतः भेदो नास्ति, ब्रह्मैव इति अयं भेदः श्रीचरणानां प्रक्रियायाम्। अत एव एते वादत्रयेण भेदं विभजन्ति। भामतीकारस्य अवच्छेदवादः, विवरणकारस्य प्रतिबिम्बवादः, सुरेश्वराचार्यस्य आभासवादः, गौडपादस्य अजातवादः, शंकराचार्यस्य विवर्तवादः इति एवं चतुर्धा पंचधा वा वादान् विभजन्ति व्याख्यानकाराः। भामतीकारस्य स्मरसि अवच्छेदवादः, विवरणकारस्य प्रतिबिम्बवादः, सुरेश्वराचार्यस्य आभासवादः इति वदन्ति। यद्यपि अत्र आभासवादः इति सुरेश्वराचार्येण नोक्तं, श्रीचरणैरपि नोक्तम्, अत्र दृष्टान्तः दृष्टान्तत्वेनैव ग्राह्यः। भाष्यकारः अवच्छेदो वा एतत् सर्वं वा दृष्टान्तमात्रम्। अत एव वादयोर्भेदः कः? भेदः किमर्थः? प्रतिबिम्बो वा घटाकाशवद् वा उभावपि दृष्टान्तभूतौ ब्रह्मैव अस्ति इति साक्षात् ब्रह्मत्वं प्रतिपादयन् भाष्यकाराः जीवत्वं वा जगत् वा प्रत्ययमात्रं मन्यन्ते, प्रतीति अध्यासमात्रं मन्यन्ते। अध्यासः इत्युक्ते प्रत्यय, अन्यथा बुद्धिः अस्ति तावदेव, अन्यथात्वं नास्ति, ब्रह्मैव अस्ति, अन्यथात्वं बुद्धिरेव, अन्यथा पदार्थो नास्ति। ते अनिर्वचनीय पदार्थ उत्पत्तिः स एव मुख्यतया भेदः। अनिर्वचनीय पदार्थो अस्ति, जीवः किञ्चित् ब्रह्मणः किञ्चित् भेदरूपेण अस्ति, सः पारमार्थिकतया एको भवति। एतत् किञ्चित् द्वैताद्वैतवद् भाति। यद्यपि ते द्वैताद्वैतिनो न भवन्ति, किन्तु प्रक्रिया तथा भाति, श्रोतॄणां तथा भाति द्वैताद्वैतवत्। अत एव श्रीचरणैरुच्यते अध्यासकालेऽपि ब्रह्मैव जगदपि ब्रह्मैव, ब्रह्मविहाय नास्ति किञ्चित्। प्रतिबिम्बवादः सुरेश्वराचार्याणाम् आभासवादः इति व्याख्यानकारैर्निश्चितः। यद्यपि सुरेश्वराचार्यः स्वयम् आत्मानम् आभासवादिनं न मन्यते, आत्मानं तथा न प्रस्तौति। इक गौडपादाचार्यम् अजातवादिनं, शंकराचार्यं विवर्तवादिनं मन्यन्ते। अंद्रे विवर्तवादः इत्युक्ते जगत् किञ्चित् जायते, जगत् व्यावहारिकसत्ता अस्ति। गौडपादाचार्यः व्यावहारिकसत्तामपि नाङ्गीकरोति, केवलं ब्रह्मैव इति ते मन्यन्ते। किन्तु अजातवादस्तु स्वरूपः ब्रह्मदृष्ट्या ब्रह्म न जायते, ब्रह्मैव तिष्ठति इति ब्रह्मदृष्ट्या उच्यते। यदा जगत् विवर्त इत्युक्ते कल्पितः अध्यासरूपेण, जगत् अध्यस्तः कल्पितः इत्युक्ते तात्पर्ये अजातमेव भवति। कल्पितं विवर्तवादः अथवा कल्पितम् इत्युक्ते जगत् कल्पित, सर्पः कल्पितः उक्ते रज्जुरेव अस्ति इति भवति। अतएव अजातवादः अन्यः, विवर्तवादः अन्यः इति वादभेदः न कार्यः। अर्थतः एक एव। यो अजातवाद उच्यते तस्यैव तात्पर्यं, तदेव तात्पर्यं विवर्तवादस्य। यद् विवर्तवादमुच्यते तस्यैव तात्पर्यम् अजातवादः। अत्र वादभेदः। अत एव गौडपादाचार्यस्य अन्यः, शंकराचार्यस्य अन्यः। शंकराचार्यः जगत् किञ्चित् मायिकसृष्टिर्भवतीति अङ्गीकुर्वन्ति इति ते मन्यन्ते। भाष्यकाराः मायिकसृष्टिम् अङ्गीकुर्वन्ति, गौडपादस्तु मायिकसृष्टिमपि नाङ्गीकरोति, केवलम् अजातमेव इति। अत एव गौडपादस्य अजातवादः बौद्धानां समीपमस्ति, बौद्धैः साम्यं वहति। अत एव अजातवादः तेभ्यः आनीतः। शंकराचार्यः किञ्चित् मिथ्याम् अङ्गीकरोति,
मिथ्यापदार्थम् अत एव विवर्तवादम् अङ्गीकरोति। अत एव गौडपादाचार्यः बौद्धैः अति समीपतमः, शङ्कराचार्यः किञ्चित् दूरमपगच्छति इति एवं कल्पनां बहु कुर्वन्ति। एते सर्वेपि कल्पनाः निरस्ताः श्रीचरणैः। गौडपादो वा शङ्करो वा सुरेश्वरो वा सर्वेषाम् एकमेव तात्पर्यम्। अत्र त्रयाणां वादत्रयं कृतम्। अजातवादः, सुरेश्वराचार्याणाम् आभासवादः, शङ्कराचार्यस्य विवर्तवादः। एवं वादत्रयं कुर्वन्ति। पुनः वादद्वयं व्याख्यानकाराणां वादद्वयं, प्रतिबिम्बवादः, अवच्छेदवादः इति। पंचसु वादेषु इक परस्परं मतभेदः, कश्चन एकम् अङ्गीकरोति, कश्चन अन्यम् अङ्गीकरोति, कश्चन अन्यन्न युज्यते इति विवादं करोति, तन्निन्दति, दोषं प्रदर्शयति। प्रतिबिम्बवादे अवच्छेदवादी दोषं प्रदर्शयति, अवच्छेदवादे प्रतिबिम्बवादी प्रदर्शयति। एवं परस्पर दोषारोपणं कृत्वा स्वपक्षस्यैव स्ववादः एव युक्तः इति समर्थयितुं प्रयतते। वादान्तरे दोषं प्रदर्शयन्तः स्ववादस्यैव युक्ततरत्वं श्रेष्ठत्वं प्रतिपादयन्ति। एवं परस्परकलहः दृश्यते। श्रीचरणैरुच्यते एते सर्वेपि प्रक्रियाः दृष्टान्तभूताः। एते वादाः दृष्टान्ताः एव, प्रक्रियामात्राः। सर्वेषां तात्पर्यम् एकत्रैव अस्ति। व्यवहारकाले दृश्यते केवल प्रतीतिः, स्वरूपे ब्रह्मैव, तावदेव। अत एवं भेदः न कार्यः। दृष्टान्तः दृष्टान्तत्वेनैव ग्राह्यः। एतत् प्रसङ्गवशात् किमपि उक्तम्, अग्रे गच्छामः। प्रतिबिम्बप्रसङ्गः आगतः इति किञ्चित् उक्तम्, अग्रे गच्छामि। प्रतिबिम्बप्रवेशवत् इति चेत् अत एव व्याख्यानेषु ये मतभेदाः सन्ति, एवं वादभेदाः, एकैकवादस्य समर्थनम्, अन्यवादस्य निन्दा, क्वचित् एकैकस्य अर्थकरणकालेपि, वाक्यार्थकरणकाले अथवा महावाक्यस्य अर्थकरणकाले पुनः पुनः अर्थभेदं कुर्वन्ति। प्रतिबिम्बवादिनां पक्षे अयमर्थः, अवच्छेदवादिनां पक्षे अयमर्थः। ते मन्यन्ते अहं सर्वेषां समन्वयं कुर्मः इति। ते अनन्तरकाले समन्वयं कर्तुमिच्छन्ति। प्राचीनकाले किमुच्यते, अवच्छेदवाद प्रतिबिम्बवादयोः भेदबुद्धिः कलहश्च आसीत्। अनन्तरकाले व्याख्यानकारेषु समन्वयबुद्धिर्जागृता। समन्वय इत्युक्ते को अर्थः? सर्वेषां पक्षाणां पार्श्वतः स्थापयित्वा एकैकपक्षतः अर्थं कल्पयित्वा सर्वेषां पक्षाणाम् अङ्गीकरणमेव समन्वयः इति मन्यन्ते। महावाक्यस्य अर्थः किमुच्यते, अवच्छेदवादिनां पक्षे अयमर्थः, प्रतिबिम्बवादिनां पक्षे एवमर्थः इति अनेकविषयेषु एकैकपक्षस्य पृथक् अर्थं कुर्वन्ति। पृथक् अर्थं कल्पयित्वा एवं सर्वेषाम् अङ्गीकुर्मः। अत एव तत्तत् अधिकारिभेदेन एवमुच्यते। अत एव सर्वेषाम् अन्ततो गत्वा ब्रह्मण्येव तात्पर्यम्। अत एव सर्वान् पक्षान् अङ्गीकुर्मः, एवं समन्वयं कुर्वन्ति। किन्तु समन्वयः कर्तुं न शक्यते। एकं पक्षम् अवलम्ब्य पक्षान्तरे दोषं प्रदर्शयन्ति, दोषं पश्यन्ति, तत्पक्षम् अवलम्ब्य अस्मिन् दोषं पश्यन्ति। किन्तु एते सर्वेपि दृष्टान्तभूताः। दृष्टान्ते एव विवादः कुतः इति नावगच्छन्ति। श्रीचरणैरपि समन्वयः कृतः, किन्तु श्रीचरणानां समन्वयः, एते सर्वे दृष्टान्तभूताः, प्रक्रियाभूताः। विवर्तवादः अथवा अजातवादः एते प्रक्रियारूपाः। उभयोरपि तात्पर्यम् एकमेव, उभयोरपि सर्वेषामपि तात्पर्यम् एकमेव। अत एव एते प्रक्रियाभूताः, दृष्टान्तभूताः। दृष्टान्तं गृहीत्वा दृष्टान्तविषये एट् द लेवल् आफ् दृष्टान्त वादः न कार्यः। भेदं दर्शयित्वा तस्मिन् दृष्टान्ते तथा अस्ति, अस्मिन् दृष्टान्ते एवमस्ति, अत एव स न युज्यते इति। दृष्टान्तस्तु दृष्टान्तः, दृष्टान्ते विवादः किमर्थः?
दृष्टान्तानुगुण्येन वस्तु भवति किं? दृष्टान्तत्तु दृष्टान्तः केनचित् अंशेन युज्यते, केनचित् अंशेन न युज्यते. सी रज्जुसर्पदृष्टान्तः युज्यते किम्? अथवा किमुच्यते सुवर्ण आभरणदृष्टान्तः युज्यते. सी एकैकदृष्टान्तस्य एकैकवादः इति उच्यते किम्? सर्वेषां दृष्टान्तानाम् अद्वैते तात्पर्यं प्रतीयमान नामरूपाणां प्रतीतित्वं तावदेव. दृष्टान्तबलेन सिद्धान्तं कृत्वा अन्यदृष्टान्तबलेन अन्यसिद्धान्तं कृत्वा तयोः सिद्धान्ते भेदं दर्शयन्तः परस्परदोषारोपणं कुर्वन्ति. तथा न कुर्यात्. यद्यपि व्याख्याने अस्ति, अनन्तरकालीनव्याख्यानकाराः तत् भेदं तथैव अवस्थाप्य उभवपि पक्षौ उभौ वा अथवा पक्षत्रयं वा पक्षचतुष्टयं वा यति पक्षास्तन्ति तति पक्षाः ಅಂದರೆ ತಾನ್ ಸರ್ವಾನಪಿ ಪಕ್ಷಾನ್ ಅಂಗೀಕೃತ್ಯ ಸಮನ್ವಯ ಕೃತಃ ಇತಿ ಏವಂ ಮನ್ಯಂತೆ. ಅಂದರೆ ಎಲ್ಲರೂ ಪಕ್ಷಗಳನ್ನು ಒಪ್ಪಿಕೊಳ್ತೀವಿ, ಅನೇನ ಪಕ್ಷೇನ ಅಯಮರ್ಥಃ, ಅನೇನ ಪಕ್ಷೇನ ಏವಂ ಸಿದ್ಧ್ಯತಿ, ಅನೇನ ಪಕ್ಷೇನ ಏವಂ ಸಿದ್ಧ್ಯತಿ ಇತಿ ಸರ್ವೈರಪಿ ಪಕ್ಷೈಃ ತತ್ವಂ ಸಾಧಯಂತಿ. ಅತಏವ ಸರ್ವೇ ಅಪಿ ಸಮನ್ವಯ ಕೃತಃ ಏವಂ ಮನ್ಯಂತೆ. ಅತ್ರ ಸಮನ್ವಯೋ ನಾಸ್ತಿ, ಭೇದಃ ತಥೈವ ಸ್ಥಾಪಿತಃ. भेद अंटे दृष्टान्तस्तरे अनावश्यक भेद बुद्धि तथैव अस्ति. तत् एतावान् भेदः प्राचीनाः एकं पक्षं गृहाय अन्यपक्षस्य निन्दामकुर्वन् निन्दाञ्चक्रुः. अनन्तरकालीनव्याख्यानकाराः उभावपि पक्षौ पार्श्वे स्थापयित्वा उच्यते विकल्पत्वेन अयमपि विकल्पः द्वित्रा विकल्पानपि अंगीकृत्य सर्वेषां तात्पर्यम् एकमेव इति भिन्न विकल्पान् अंगीकृत्य एकैक विकल्पं पृथक् पृथक् वर्णयन्तः पृथक् पृथक् तात्पर्यं गृह्णन्ति. एवं सर्वे अपि विकल्पाः ग्राह्याः इति मन्यन्ते. ಏನಪ್ಪ ಒಂದೇ ವಿಷಯ ಕುರಿತು ಹೌ ಕ್ಯಾನ್ ಯು ಹ್ಯಾವ್ ಮೆನಿ ಐಡಿಯಾಸ್ ಅಬೌಟ್ ದ ಸೇಮ್ ಥಿಂಗ್? ಏಕಸ್ಮಿನ್ ವಿಷये ಅನೇಕ ಅಭಿಪ್ರಾಯಾः ಕಥಂ ಸತ್ಯಂ ಭವಂತಿ? एवमेव समन्वय इत्युक्ते वयं एकं पक्षं गृहीत्वा पक्षान्तरं न निन्दामः, किन्तु सर्वानपि पक्षान् गृहीत्वा अग्रे गच्छामः. अतएव अधुनापि पश्य, अस्य वाक्यस्य अर्थं किम्? अस्य वाक्यस्य अर्थः कः? अध्यासविषये अध्यासो अविद्या इत्युच्यते. अस्य वाक्यस्य अर्थः कः इत्युक्ते साक्षात् भाष्यवाक्यस्य अर्थम् अकृत्वा साक्षात् भाष्यवाक्यस्य अर्थम् अगृहीत्वा किं ते ब्रुवन्ति विवरणपक्षे अयमर्थः, भामतीकारानुसारेण एवमर्थः, अस्यानुसारेण एवमर्थः इति पुनः पक्षद्वयस्य अर्थं ब्रुवन्ति. एवं वेदान्तः अभूत् इति वदन्ति. पक्षद्वयं तथैव स्थापयन्ति. तयोः समन्वये एव न शक्यते कर्तुं. परस्परविरोधः अस्त्येव. परस्परविरोधः अस्ति इति समन्वयः कर्तुं शक्यते. अत एव उभावपि पक्षौ अङ्गीकुर्मः, तत्तत् भेददृष्ट्या उभावपि पक्षौ अङ्गीकृत्य उभावपि वदन्तः अयमेव वेदान्तः. अत एव वेदान्तस्य एकरूपता नास्ति, समन्वयो नास्ति, अनेकमुखत्वं बहुमुखीनत्वमेव वेदान्तः इत्येव अङ्गीकुर्वन्ति. अयमेव समन्वयः इति वदन्ति. श्रीचरणाः तद् गृहीत्वा तथा न कुर्यात्. दृष्टान्तमात्रे गृहीते सति विवादः अनावश्यकः भवति. अस्तु अग्रे गच्छ. प्रतिबिम्बप्रवेशवत् इति चेत् इति न वस्त्वन्तरेण विप्रकर्षानुपपत्तेः. पश्य, वस्त्वन्तरं बिम्बात् प्रतिबिम्बः यद्यपि बिम्बसमानो न भवति, प्रतिबिम्बः बिम्बसमानो न भवति. प्रतिबिम्बम् इति बिम्बं नपुंसकमेव. बिम्बसमानं प्रतिबिम्बं न भवति, तथापि किञ्चित् न्यूनसत्ताकः. ಅಂದರೆ तथापि किञ्चित् अस्ति तस्य इति मन्यन्ते. अत एव आक्षेपकः ब्रूते पश्य न वस्त्वन्तरेण विप्रकर्षानुपपत्तेः. अत्र स्वयमेव
तत् सृष्ट्वा तदेवानुप्राविशत् स्वयमेव प्रविशति इत्युच्यते। वस्त्वन्तरमित्युक्ते प्रतिनिधिरूपेण, वस्त्वन्तरमित्युक्ते प्रतिनिधि, अन्यः अन्यरूपेण प्रविशति चेत् किं भवति? विप्रकर्षो भवति। विप्रकर्ष दूरङ्गमनं, विप्रकर्षः जानासि, विप्रकर्ष इत्युक्ते दूरं तत्र किञ्चित् व्यवधानं भवति, दूरं भवति। दूरमित्युक्ते रूपान्तरेण। विप्रकर्षस्य अनुपपत्तेः कुतः? वस्त्वन्तरे गृहीते सति विप्रकर्षो भवति, स विप्रकर्षः नोपपद्यते। ಅಂದರೆ ವಸ್ತ್ವಂತರೇಣ ನ ಭವತಿ, ಸ್ವಯಮೇವ ಭವತಿ ಇತ್ಯರ್ಥಃ ಅಷ್ಟೇ ಅಲ್ಲವೇ? ಈಗ ಅನಂತರಂ ಚತುರ್ಥಂ ಏಕದೇಶಿ ಕಥಂ ಏಕೈಕಂ ಕತಿ ಪಕ್ಷಾನ್ ಕರೋತಿ ಪಶ್ಯ ಕತಿ ವಿಕಲ್ಪಾನ್ ಕರೋತಿ. ಚತುರ್ಥಂ ಏವಂ ಅಂದರೆ ನೆನಪಿಟ್ಕೊಳ್ಳುವುದು ಸುಲಭವಾಗ್ತದೆ ಎಂದು ನಾನು ನಂಬರಿಂಗ್ ಮಾಡ್ತಾ ಇದ್ದೀನಿ. ಅನಂತರಂ ಪಶ್ಯ ಚತುರ್ಥ ವಿಕಲ್ಪಂ ಪಶ್ಯ. ಚತುರ್ಥಂ ದ್ರವ್ಯೇ ಗುಣಪ್ರವೇಶವತ್. द्रव्यगुणं प्रविशति, द्रव्यगुणं प्रविशति किं? नैयायिकाः मन्यन्ते समवायसम्बन्धेन द्रव्यगुणयोः परस्परसम्बन्धः यथा भवति, गुणः द्रव्यात् अतिरिक्तं न तिष्ठति। तद् नैयायिकानां पक्षं स्मरसि? गुणः द्रव्यात् अतिरिक्तश्चेत् न तिष्ठत्येव, नास्ति। गुणः द्रव्यात् स्वतन्त्रः, द्रव्यात् स्वतन्त्रः न भवत्येव इत्युक्ते तस्य नास्तित्वमेव। किन्तु द्रव्ये चेत् तर्हि द्रव्यमेव मन्यामहे, अत्र न, द्रव्यमाश्रित्य तिष्ठति, द्रव्यात् किञ्चित् भिन्नं तिष्ठति। पश्य, द्रव्यमाश्रित्य इव तिष्ठति, द्रव्यात् किञ्चित् पृथक्। द्रव्ये गुणप्रवेशवत्, द्रव्ये गुणप्रवेशः इति कुत्रचिदपि नास्ति। गुणः द्रव्यात् बाह्यतः आगतं चेत् प्रवेशः वक्तुं शक्यते। द्रव्यस्यैव गुणः। पुस्तकस्य आकारः, पुस्तकं द्रव्यं, पुस्तकस्य आकारः त्रिभुजाकारो वा चतुर्भुजाकारो वा, पुस्तकस्य आकारः बाह्यात् आनीय अत्र प्रवेश्यते किम्? पुस्तकस्य आकारः बाह्याद् आनीय पुस्तके प्रवेश्यते किम्? अथवा सुवर्णात् आभरणं क्रियते चेत्, सुवर्णे आभरणं क्रियते चेत् आभरण आकारः बाह्यात् आगत्य अत्र प्रविशति किम्? तर्हि द्रव्यगुणवत् इति कथमुच्यते? न, अनाश्रितत्वात् अत्र उच्यते। अत्र द्रव्यगुणयोः आश्रय आश्रितभावो अस्ति। आश्रितमित्युक्ते आश्रय आश्रितभावः, द्रव्यम् आश्रयः, गुणः आश्रितः। द्रव्यम् आश्रयः, गुणः आश्रितः। आश्रय आश्रितभावः तथा नास्ति, अनाश्रितत्वात्। अत्र जीवः ब्रह्म आश्रित्य कश्चन अन्यो जीवो नास्ति अत्र। ಅಂದರೆ ಬ್ರಹ್ಮಾಶ್ರಿತಃ ಕಶ್ಚನ ಅನ್ಯೋ ಭವತಿ, ಸ ಅನ್ಯಃ ಪ್ರವಿಶತಿ ಇತಿ ನೋಚ್ಯತೆ, ಸ ಏವ ಪ್ರವಿಶತಿ ಇತ್ಯುಚ್ಯತೆ. ತೈತ್ತರೀಯ ಭಾಷ್ಯೇಪಿ ಇಯಂ ಪ್ರವೇಶಚರ್ಚಾ ವಿಸ್ತರೇಣ ಕೃತಾ, ತತ್ತುಲಯಿತವ್ಯಃ. ತೈತ್ತರೀಯ ಭಾಷ್ಯೇಪಿ ಅಯಮೇವ ಚರ್ಚಾ ಪ್ರವೇಶಚರ್ಚಾ ತತ್ರಾಪಿ ಕೃತಾ ವಿಸ್ತರೇಣ, ಏವಮೇವ ಬಹುವಿಸ್ತರೇಣ. द्रव्ये गुणप्रवेशवदिच्छेतित्य न, अनाश्रितत्वात्। नित्यपरतन्त्रस्यैव आश्रितस्य गुणस्य द्रव्ये प्रवेशः उपचर्यते। वस्तुतः तत्र प्रवेशः नास्त्येव, प्रवेशवत् प्रविष्टवत् उच्यते। प्रविष्टवत् किमर्थम् इत्युक्ते किञ्चित् भेदो अस्ति इति, कश्चन भेदो अस्ति, ईषत् भेदो अस्ति इति तथा उच्यते। तदेव उच्यते नित्यपरतन्त्रः। गुणः नित्यपरतन्त्रः। स्वतन्त्रः पदार्थः अस्ति चेत् तम् आश्रयति इति वक्तुं शक्यते। नित्यपरतन्त्रः,
नित्य इत्युक्ते सदा परतन्त्र, सदा परतन्त्रश्चेत् गुण अत्र नास्ति, किन्तु अहं वदामि अद्वैतिना मन्यन्ते नित्यपरतन्त्रस्य स्वतन्त्रमेव नास्ति, तर्हि गुणस्य स्वतन्त्रसत्ता किमर्थम् अङ्गीक्रियते? गुणो नाम नास्त्येव, द्रव्यश्चैव अवस्थान्तरं, द्रव्यस्यैव अवस्थान्तरं, तर्हि गुणः इति किमर्थमुच्यते? नित्याश्रितः नित्यपरतन्त्रः, नित्यपरतन्त्रो नाम द्रव्यमेव, द्रव्यस्यैव रूपं, द्रव्यस्यैव रूपं पृथक् इति किमर्थमुच्यते? शब्दः किमर्थः? अपरशब्देन किमर्थमुच्यते? नित्यपरतन्त्रस्य आश्रितस्य गुणस्य द्रव्ये प्रवेशः उपचर्यते, तत्र गुणः अङ्गीकृत्य उच्यते। गुणो नाम कश्चन अस्ति इति, स तु नित्यपरतन्त्र इति, नित्यपरतन्त्रत्वात् बाह्यात् आनीय न प्रविष्टः, तत्रैव स्थित्वा किञ्चित् भिन्न इव, तत् औपचारिकमेव उच्यते, न तु वस्तुतः। तथापि यद्यपि औपचारिकतया अङ्गीक्रियते तथापि स न युज्यते। सिद्धान्ती ब्रूते, सिद्धान्ती अल्ल आक्षेपकः ब्रूते, आक्षेपपक्षः एव, यद्यपि आक्षेपस्य पक्षः सिद्धान्ती पूर्णतया नाङ्गीकरोति, अंशतः अङ्गीकरोति, प्रवेशः न युज्यते इति वक्तव्यम्। आक्षेपः यदाक्षिपति स एव सिद्धान्तस्य अभिप्रायः, कि येन केनापि प्रकारेण प्रवेशः न युज्यते। सिद्धान्ती अपि तथैव ब्रूते, येन केनापि प्रकारेण प्रवेशः न युज्यते एव। एकदेशी कल्पयितुमिच्छति, विविधविकल्पान् करोति, न तु ब्रह्मणः स्वातन्त्र्यश्रवणात् तथा प्रवेशः उपपद्यते। ब्रह्मणः स्वातन्त्र्यश्रवणात् तथा प्रवेशः नोपपद्यते। ब्रह्म स्वतन्त्रत्वात्, ब्रह्म सर्वथा स्वतन्त्रत्वात् प्रवेशः नोपपद्यते। ब्रह्मणः स्वातन्त्र्यश्रवणात्, ब्रह्म सर्वथा स्वतन्त्रो अस्ति, स्वतन्त्रो अस्ति इत्युक्ते अत्र अन्यसाहाय्येन, गुणः इत्युक्ते परतन्त्रः, परतन्त्रमूलकं प्रवेशः किमर्थः? स्वयं प्रविशति ब्रह्म, स एव पूर्वोक्तकारणमेव। ब्रह्म तदेवानुप्राविशतीति, ब्रह्मैव स्वयं प्रविशति इत्युक्ते ब्रह्म विहाय कस्यचन किमुच्यते? आश्रितस्य प्रवेशः किमर्थमुच्यते? आश्रितस्य प्रवेशः किमर्थः? स्वयमेव उच्यते। अतएव स्वतन्त्रस्य किमुच्यते? स्वातन्त्र्यश्रवणात् तथा प्रवेशः नोपपद्यते। पंचमपक्ष फले बीजवत् इति चेत् अत्र ಇದು ನೋಡಿ, अपौरुषेय वाक्यस्य अर्थः शास्त्रमेव ब्रूयात् अल्लवे? शास्त्रಕ್ಕೆ बिडी, शास्त्रं ब्रूयात् ब्रवीतु, तत्परित्यज्य किमर्थम् अनुमानप्रमाणेन स्वबुद्ध्या कल्पयति? शास्त्रीय विषयेषु शास्त्रमेव प्रमाणं, शास्त्रमेव ब्रूयात्, वयम् अस्माभिर्न कल्पना कार्या, किन्तु अनावश्यक व्यर्थकल्पनाम्, एतानि कल्पनानि सर्वाण्यपि अनुमानरूपाण्येव लौकिकपदार्थान् दृष्ट्वा एतान् विविधविकल्पान् करोति। ब्रह्मणस्तु टैमप्प लौकिक कल्पना नास्ति, केवलं शास्त्रोक्तमेव यथावत् ग्राह्यम्। अस्तु अग्रे गच्छामः। किं भवति? फले बीजवत् इति, फले बीजं कथं प्रविशति? फलादेव उत्पद्यते, प्रविशति किं बीजं? फले बीजं न प्रविशति, तत्रैव अस्ति चेदपि तत् अस्ति इत्युक्ते तस्मात् जायते इति। बीजं फलात् जायते। फलं यथा यथा वर्धते, फलं यथा यथा जायते वर्धते, तथा बीजमपि आत्मनि वर्धते। तथा जीवः यथा यथा ब्रह्म वर्धते जगद्रूपेण, तथा जीवोऽपि अंतर्गतः एव, अंतर्भूतात् आत्मनः सकाशात् जायते। किम्
तथापि जीवस्य जनिरेव उक्ता भवति, तदपि न युज्यते। आक्षेपकः ब्रूते न ಓಕೆ, ಅಂಶ ಕರೆಕ್ಟೇ. ನೋ ಈವನ್ ಗುಣ ಅದೇನು ದ್ರವ್ಯ ಗುಣವೂ ಆಧಾರಾಧೇಯವೇ, ಅದು ಆಶ್ರಿತ. ಅಂದರೆ ದ್ರವ್ಯ ಗುಣವೇನೋ ಆಶ್ರಿತ ಅಂದರೆ ನಿತ್ಯಪರತಂತ್ರ. ಅತ್ರ ಸರ್ಪಃ ನಿತ್ಯಪರತಂತ್ರೋ ನಾಸ್ತಿ. ಆಧಾರಾಧೇಯ ಇತ್ಯುಕ್ತೆ ಪಟಲೇ ಪುಸ್ತಕವತ್ತು, ಅಂದರೆ ಟೇಬಲ್ ಮೇಲೆ ಪುಸ್ತಕ ಇಟ್ಟ ಹಾಗೆ ಆಧಾರಾಧೇಯ. ಅಂದರೆ ಪಾಷಾಣಂ ಪ್ರವಿಶತಿ ಪುನಃ ಪಾಷಾಣಾತ್ ಬಹಿರ್ಗಚ್ಚತಿ. ಅಂದರೆ ಪೃಥಕ್ ಪದಾರ್ಥ ಅಂತಃಪ್ರವಿಶ ಅಂದರೆ ಮುಚ್ಯತೆ ಘಟೆ ಬದರವತ್ ಇತಿ, ಘಟೆ ಫಲವತ್. ಆಮ್ರಫಲಂ ಘಟೆ ಯಥಾ ಸ್ಥಾಪ್ಯತೆ ಪುನಃ ಘಟಾತ್ ಅಪನೀಯತೆ, ತಥೈವ ಆಧಾರಾಧೇಯ. ಫಲೆ ಬೀಜವತ್ ಇತಿ ಅಂಗಾಂಗಿ ಭಾವ. ಇವೆಲ್ಲವೂ ಈ ಸಂಬಂಧ ಏತೆ ವಿವಿಧ ಸಂಬಂಧಾಃ ಸರ್ವೇ ಅಪಿ ನೈಯಾಯಿಕೈಃ ವೈಶೇಷಿಕೈಃ ಕಲ್ಪಿತಾಃ ಸಂಬಂಧಾಃ. एकैकमपि सम्बन्धमानीय तन्निराकरोति. एते सर्वेपि वैशेषिकैर्कल्पिताः. आक्षेपक न सावयवत्वबुद्धिक्षयोत्पत्तिविनाशादिधर्मवत्वप्रसङ्गात् तदा को भेदो दोषः कः? सावयवत्वदेशः. सी फलं तु सावयवं, फले बीजानि सन्ति अवयवरूपेण. एवं चेत् ब्रह्मणः सावयवत्वप्रसङ्गः, ब्रह्मणः अवयवं जीवः इति भवति, अवयवः जीवः इति वद्भवति. अवयवः ब्रह्मणः जीवः इति इव भवति वृद्धि. न केवलं सावयवः, बीजं यथा वर्धते फलात् वर्धते, सो अत एव ब्रह्मणः सकाशात् जीवः वर्धते इति. जीवः वर्धते किं? वृक्षात् शाखावर्धनवत्, शाखावृद्धिवत्. अत एव सावयवत्व वृद्धि क्षय उत्पत्ति विनाशादि धर्मवत्व इत्यादि धर्माणां प्रसंगो भवति. ಅಂದರೆ ಇತ್ಯಾದಿ ಅನೇಕ ಲೌಕಿಕ ಪದಾರ್ಥವತ್ ಸರ್ವೇ ಗುಣಾಃ ಬ್ರಹ್ಮಣಿ ಊಹಿತಾಃ ಕಲ್ಪಿತಾಃ ಭವಂತಿ ಅಲ್ಲವೇ? ಸಾವಯವತ್ವ ವೃದ್ಧಿಕ್ಷಯೋತ್ಪತ್ತಿ ವಿನಾಶಾದಿ ಧರ್ಮವತ್ವ ಪ್ರಸಂಗಾತ್ ಅಂದರೆ ನ ಚೈವಂ ಧರ್ಮವತ್ವಂ ಬ್ರಹ್ಮಣಃ ಏವಂ ಏತೆ ಧರ್ಮಾಃ ನ ಸಂತಿ. ಸಾವಯವತ್ವ ವೃದ್ಧಿಕ್ಷಯ ಉತ್ಪತ್ತಿ ವಿನಾಶ, ವೃದ್ಧಿಕ್ಷಯ उत्पत्ति विनाश ಎಲ್ಲ ದೇಹस्य भवन्ति. देहः सावयवः, तत्र वृद्धि अस्ति, क्षयोपि अस्ति, उत्पत्ति अस्ति, नाशोपि अस्ति इत्यादि देहवत् सर्वगुणाः आत्मनि कल्पिताः भवेयुः. तथा किन्तु आत्मा देहवत् सावयवादि गुणवान् न भवति. न चैवं धर्मवत्वं ब्रह्मणः कुतः अजो अजरः इत्यादि श्रुतिन्यायविरोधात्. अजः अजरः इति इत्यादिकं ब्रह्मणि एते गुणाः निषिद्धाः अन्यत्र. पुनरपि एकदेशी अस्य एकदेशी षष्ठं कल्पयति, षष्ठं विकल्पं कल्पयति. किं ब्रूते एकदेशी? अन्य एव संसारी परिच्छिन्न इव प्रविष्ट इति. ओके, संसारी अन्यः, ईश्वर अन्यः परिच्छिन्न इव प्रविष्टः इति. अन्यः एव जीव इत्युक्ते परिच्छिन्नः इत्युक्ते यथा घटे अदे ಐ ಥಿಂಕ್ ಅದು ಸರ್ಗ ಅದೇನು ಸರ್ಪ ಪಾಷಾಣವತೆ ಭಾತಿ ನ ಅದು మరి ಏನು ಹೇಳ್ತಾರೆ ಭೇದ ನೋಡಬೇಕು. ಆನಂದಗಿರಿ ಟೀಕಾಯಾಂ ಕಿಮುಕ್ತಂ ಅತ್ರ ಸಂಸಾರಿ ಪರಿಚ್ಛಿನ್ನಃ ಅನ್ಯಃ ಇವ ಪ್ರವಿಷ್ಟ. ಪರಿಚ್ಛಿನ್ನಃ ಇತ್ಯುಕ್ತೆ ತಸ್ಮಾತ್ ಪರಿಚ್ಛಿನ್ನಃ ನ ಸೇಯಂ ದೇವತೈಕ್ಷತಾ. ಅತ್ರ ಛಾಂದೋಗ್ಯ ಉಚ್ಯತೆ ಸೇಯಂ ದೈವತ ಅಂದರೆ ಸೈವ ದೇವತ. ಯಾ ದೇವತ ಸಂಕಲ್ಪಂ ಅಕಾರ್ಷೀತ್ ಸೈವ ದೇವತ ಸೃಜತಿ, ಸೈವ ದೇವತ ಪ್ರವಿಶತಿ. ಸಂಕಲ್ಪಂ ಕರೋತಿ, ಸೃಜತಿ ಮತ್ತೆ ಪ್ರವಿಶತಿ. ಏತತ್ರಯಮಪಿ ಸ ಏವ ಕರೋತಿ. ಅತएव ಸೇಯಂ ದೇವತಾ ಐಕ್ಷತಾ ಇತ್ಯಾರಭ್ಯ ನಾಮರೂಪೇ ವ್ಯಾಕರವಾಣಿ इति तस्याः एव व्याकरणप्रवेशकर्तृत्वश्रुतेः. तस्यैव ईक्षण व्याकरणप्रवेश.
ईक्षणव्याकरणप्रवेशानाम् एकस्यैव क्रियाः एकस्यैव कर्तृत्वम् ईक्षणस्य व्याकरणस्य प्रवेशस्य एतेषां त्रयाणाम् एकस्यैव कर्तृत्वं प्रवेशकर्तृत्वश्रुतेः तथा तत् सृष्ट्वा तदेवानुप्राविशत् इति स एतमेव सीमानं विदार्य एतया द्वारा प्रापद्यत तैत्तरीय स एतमेव सीमानं विदार्य ऐतरेय अस्माभिरुक्तं सीमा इत्युक्ते दिस् शिरसि सीमानं विदार्य तत्र एतया द्वारा प्रापद्यत అంటే బ్రహ్మరంధ్ర ద్వారా అంత ప్రాపద్యత ఇది సర్వాణి రూపాణి విచిత్య ధీరః ఇతో కిముచ్యతే తైత్తరీయ ఆరణ్యకే అది పురుష సూక్తం ఇది సర్వాణి రూపాణి విచిత్య ధీరః నామాని కృత్వా అభివదన్ యదాస్తే అది ನೋಡಿ నామాని రూపాణి విచిత్య ఇత్యుక్తే వివేకం కృత్వా పృథక్ కృత్వా ధీరః ఇది చైతన్య స్వరూపం బ్రహ్మ నామాని కృత్వా సర్వాణి రూపాణి విచిత్య నామాని చ కృత్వా अभिवदन् नामानि च कृत्वा अभिवदन् एतत् सर्वम् अनेन नाम्ना एकैकरूपम् अभिवदन् आस्ते అంటే स एव वर्तते त्वं कुमार उत वा कुमारी त्वं जीर्णो दण्डेन वञ्चसि अत्र त्वं कुमारः परमात्मानम् अधिकृत्य उच्यते उद्दिश्य उच्यते परमात्मा त्वं कुमारः त्वमेव कुमारी ಅಂದರೆ प्रपञ्चे ये कुमाराः कुमारी दृश्यते ते सर्वेपि ब्रह्मैव न केवलं त्वं कुमारः अथवा कुमारी कुमारी इत्युक्ते बालकः बालिका किन्तु वृद्धोपि त्वमेव त्वं युवकः त्वमेव वृद्धोपि त्वमेव प्रपञ्चे ये दृश्यन्ते एते सर्वेपि ब्रह्मैव त्वं जीर्णः इत्युक्ते वृद्धः त्वं जीर्णोऽसि दण्डेन वञ्चसि इति अवगतं पूर्वमुक्तं किम् तसी दण्डेन दण्ड इत्युक्ते सामान्यदण्ड वञ्चसि इत्युक्ते वञ्चशब्दः अत्र गमनार्थे वञ्चशब्दस्य अर्थः गमनमप्यस्ति वञ्चशब्दस्य धातु वदामि स विचित्रधातुः वञ्चशब्दस्य गमनमस्ति दण्डेन गच्छति अन्टे वृद्धः दण्डसाहाय्येन चलति खलु वक्षि वाञ्च ದಂಡಃ ವಂಚತಿ ಎಲ್ಲಿದೆ ಅಪ್ಪ ವಸ ವಂಚ ವಾ ಗತಿಗಂಧನಯೋ ವಾಕ್ಷಿ ವಾಂಕ್ಷತಿ ವಾಂಛತಿ ಅಸ್ತಿ ವಾಂಛತಿ ಇಚ್ಛಾಕರ್ಮ ಅತ್ರ ನಾಸ್ತ್ಯಪ್ಪ ವಂಚತಿ ಇತ್ಯುಕ್ತೆ ಗಚ್ಚತಿ ಇತ್ಯೇವ ಅರ್ಥಃ ಅತ್ರ ಧಾತುರ್ನೋಕ್ತಃ ವಿಜಿರ್ ವಂಚತಿ ಇತ್ಯುಕ್ತೆ ಗಚ್ಚತಿ ಏವ ओके त्वं जीर्णः त्वं वृद्धः ಅಂದರೆ त्वं कुमारोपि बालः शिशुरपि त्वमेव कुमारोपि युवकः युवती अपि त्वमेव वृद्धोपि त्वमेव दण्डेन वञ्चसि ಅಂದರೆ सर्वरूपेषु त्वमेवासि इति तत्तत् रूपेण परिणमते इति नोच्यते त्वमेव मनुष्यः त्वमेव युवकः त्वमेव वृद्धः त्वमेव शिशुः त्वमेव वृक्षः त्वमेव एतत् सर्वरूपेण भासि एतत् रूपेण जायसे इति नोच्यते पश्य तत्तत् रूपेण जगद्रूपेण जगदन्तर्गतपदार्थरूपेण न जायते तत्तत् रूपेण कल्प्यते केवलम् अध्यासः नाममात्रभेदः त्वं कुमार इति च पुरश्चक्रे द्विपदः आदौ द्विपदम् इत्युक्ते मनुष्यादिरूपं मनुष्याः पक्षिणः द्विपदाः एवं किल पक्षिणोपि द्विपदाः मनुष्योपि द्विपदाः पुरश्चक्रे द्विपदः ಮತ್ತೆ ಚತುಷ್ಪದ ಇತ್ಯುಕ್ತೆ अन्य जीवाः प्राणिनः समय आयतप्ಪ ओके समापयामि रूपं इति मंत्रवर्णाच्च परादन्यस्य न परादन्यस्य प्रवेशः इति मंत्रवर्णात् अनेन किं ज्ञायते न परादन्यस्य प्रवेशः परात् अन्यस्य प्रवेशो नास्ति स्वस्यैव अस्तु ಇನ್ನೂ ಪ್ರವೇಶ ಅಸ್ತಿ ಒಂದೇ ಇದೆ ಹೆಚ್ಚಿಲ್ಲ ಐ ಥಿಂಕ್ 1 ಪ್ಯಾರಾಗ್ರಾಫ್ ನಾಳೆ ಮುಗಿಸ್ಬಿಡ್ತೀವಿ ಹೆಚ್ಚೇನಿಲ್ಲ ಇಕಃ ಆಕ್ಷೇಪ ವೇದಾಂತೀವ ಭಾತಿ ಇದು ಯಾರು ಇತಿ ಸ್ಪಷ್ಟಂ ನ ಗ್ರಹೀತುಂ ಶಕ್ಯತೆ ಯಾಕಂದರೆ ಇದೇ ನಮ್ಮ ಸಂಪ್ರದಾಯ
सिद्धान्ती कदाचित् साङ्ख्यपक्षं गृहीत्वा पूर्वपक्षिणं गृहीत्वा वादं करोति ಅಂದರೆ ಸಿ ಆಕ್ಷೇಪಕಸ್ಯ ಅಭಿಪ್ರಾಯಾः ಸಿದ್ಧಾಂತಿ ಸಮ್ಮತ एव ಇಷ್ಟು ಮಾತ್ರ ವಕ್ತುಂ ಶಕ್ಯತೆ ಸಿ ಆಕ್ಷೇಪಕ ಸಿದ್ಧಾಂತಿ एव वा इति न शक्यते वक्तुं किन्तु इश्यू बेस्ड अंगीकार एव ಅಂದರೆ ವಿಷಯ ಅಂದರೆ ವಿಷಯಾः अभिप्रायमाश्रित्यैव अंगीकारः तत्तत् अभिप्राये एव अंगीकारः किन्तु सर्वथा आक्षेपकेन इव सर्वथा आक्षेपकस्य एकत्वं न भवति आक्षेपकेन सर्वथा एकत्वं नोच्यते किन्तु यो सत् वदति तद् अंगीकुर्मः अथवा आक्षेपकः एव सिद्धान्ताभिप्रायं गृहीत्वा ब्रूते इति मन्तव्यम् अल्लवे ಅಂದರೆ ಏಕೈಕಸ್ಮಿನ್ ವಿಷಯ ದ ಆಲ್ಟರ್ನೇಟಿವ್ ಅದೇನು ವಾದಿಗಳು ಚೇಂಜ್ ಆಗ್ತಾರೆ ಏಕಸ್ಮಿನ್ ವಿಷಯ ವಾದಿ ಏಕತಾ ಆಕ್ಷೇಪಕೋ ಭವತಿ ಅನ್ಯಃ ಸಿದ್ಧಾಂತಿ ಭವತಿ ಕದಾಚಿತ್ ಅನ್ಯತ್ರ ಸ ಆಕ್ಷೇಪಕೋ ಭವತಿ ಅಯಂ ಸಿದ್ಧಾಂತಿ ಅತಏವ ತತ್ ತಥಾ ವಕ್ತುಂ ನ ಶಕ್ಯತೆ ಆಕ್ಷೇಪಕಸ್ಯ ಅಭಿಪ್ರಾಯಾः ಸಿದ್ಧಾಂತಿ ಸಮ್ಮತಾः ಏತಾವತ್ತು ಶಕ್ಯತೆ ವಕ್ತುಂ ಅಂದರೆ ಆಕ್ಷೇಪಕः येन केनापि प्रकारेण प्रवेशः न युज्यते इति प्रतिपादयितुम् इच्छति स एव सिद्धान्तिनः अभिप्रायः प्रवेशः येन केनापि प्रकारेण वास्तविकप्रवेशः न युज्यते तर्हि प्रवेशस्य को अर्थः इति अन्ततो गत्वा सिद्धान्ती ब्रूते अस्तु ओ ओम शान्तिः शान्तिः शान्तिः